नीलाम्बरो नीलवपु किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालं मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते। यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते। गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालं मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते। यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते। गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। शनैश्चराय नमः।
नीलाम्बरो नीलवपु किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालम् मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालम् मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। शनैश्चराय नमः।
नीलवपु किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालं मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उर्मे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालं मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उर्मे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो
किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालं मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उर्मे पातु मन्दश्च जनुनी पातु पावहः जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते कः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालं मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उर्मे पातु मन्दश्च जनुनी पातु पावहः जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते कः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु
किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालं मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालं मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु
किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालं मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालं मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु
किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालं मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते कः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालं मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते कः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु
किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालं मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते कः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालं मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते कः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु
किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालं मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते पठे शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालं मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते पठे शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु
किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालम् मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालम् मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु
किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालम् मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शनैश्चरः पातु भालम् मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उरुमे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम्। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। नीलाम्बरो नीलवपु
किरीटी गृध्रस्थितस्त्रिकरधनुर्धरश्च चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः शनैश्चरः पातु भालं मुखं भक्तवत्सलः कण्ठं मे पातु विकटः स्कन्धौ पातु महाभुजः ध्वजिनी पातु मे बाहु हृदयं पातु रविजः नाभिं विंशतिनेत्रश्च कटिं पातु शिखिध्वजः उर्मे पातु मन्दश्च जनुनी पातु पावहन् जङ्घे मे पातु संवरतः पादौ पातु सुनिर्मलः सर्वाणि च ममाङ्गानि पातु भास्करनन्दः य इदं कवचं दिव्यं सर्वबाधाविनाशनम् यः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते कः पठेत् शृणुयाद्वापि सर्वदुःखैः प्रमुच्यते गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् गतराज्यं पदं चैव पुनः प्राप्नोति निश्चितम् इति श्रीब्रह्माण्डपुराणे शनैश्चरकवचं सम्पूर्णम् ॐ शं शनैश्चराय